हरि ओम नमस्ते गुणदेव प्रत्यक्षं तत्त्वसिद्धमेकलं कर्तासिद्धमेकलं दत्तासिद्धमेकलं वर्तासिद्धमेश्वरं कलितं ब्रह्माजं साक्षादात्मासि नित्यां ऋतं मुज्मि सत्यं मुज्मे अवतु मां मधु वक्तारं श्रोतारं दातारं धातारं अनुचानमशुचम पश्चात् तद पुरसाद उत्तरा तद दक्षिणा तद चौर्ध्वात् अवाधरात् ताद सर्वतो मां पायि पायि समन्तात् ततो मां मय स्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयादं सच्चिदानन्दाद्वितीयोऽसि प्रत्यक्षं ब्रह्मासिदं ज्ञानमेव विज्ञानमयसि सर्वं जगदं त्वत्तो जायते सर्वं जगदं त्वत्तः सर्वं जगदं त्वयि लयमेष्यति सर्वं जगदं त्वयि प्रत्येकं भूमिरापो नलो नीलो वा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतातं देहत्रयातीतातं कालत्रयातीतातं सायत्रातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वस्वरूपं गणादिं पूर्वमुच्चार्यं वर्णादिं जलन्तरमनुस्वारपरधरा अर्धेन्दुलसितं तारेण रुद्धमेतत्त्वमनुस्वरूपं गकारपूर्वरूपमकारो मध्यमरूपमनुस्वारचान्तिरूपं बिन्दुरुत्तररूपं नादसन्धानं संविधा सन्धि सैषा गणेश विद्यागणकऋषिनिषु छन्दागणपतिदेवता ओम गंगणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुरस्तं पाशमङ्कुशधारणं मृदं च वर्धमस्तर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्युतम् आविर्भूतं च सृष्टात् प्रकृते पुरुषात् परम् एवं ध्यायन्ति नित्यं स योगियोगिनां वरः। नमो प्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः।